देखा था। देखा है। साकार आए। कला देखा है। वो बढ़िया चीज। ଆଜ୍ଞା, ଜୟ ଜଗନ୍ନାଥ। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। ତମେ ତ ଯାଉଛ କାହିଁ? ତମର ତ କାହିଁ ଆସିବ? ତମେ ତ କାହିଁ ହରି ବୋଲେ ପକଉନ? ମୁଁ କହିଲି, ମୁଁ କଣ ଜନ୍ ଭାଇ କାହିଁ ହରି ବୋଲେ ପକଉଛନ୍ତି? ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। କସ୍ତୁରୀ ତିଳକಂ ଲଲାଟ ପଟଳେ ବକ୍ଷସ୍ଥଳେ କୌସ୍ତୁଭ ନାସାଗ୍ରେ ବରମୌକ୍ତିକಂ କରତଳେ ବେଣୁକରେ କଙ୍କଣ ସର୍ବାଙ୍ଗେ ହରିଚନ୍ଦनं ସୁଲଳିତಂ କଣ୍ଠେ ଚ ମୁକ୍ତାବଳୀ ଗୋପସ୍ତ୍ରୀ ପରିବେଷ୍ଟିତା ବିଜୟତେ ଗୋପାଳଚୂଡ଼ାମଣିः। ॐ नमः। अथो पञ्चदशोऽध्यायः श्रीपुरुषोत्तमयोगः। श्रीभगवानुवाच। ऊर्ध्वमूलमधस्ताकमस्मत्थं प्राहुरत्यय छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ति प्रसुता पुराणी कृतिस्थानिकर्षति। ହରି ବୋଲ, ହରି ହରି ବୋଲ, ହରି ହରି ବୋଲ। मतिस्परः गृहीत्वैतानि संयाति वायुगन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तस्थितं वापि पुण्यानं वा गुणान्वितौ न मूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यदन्तो योगिनश्चैन पश्यन्तात्मानवस्तु गामा विश्वच भूतानि धारयामहमोजसा उष्णामि चौषधि सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानस्तमायुक्त भजवन्यं चतुर्विधा सर्वश्च चाहं हृदि सन्निविष्टो मतस्मति ज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतवेदविदेद चाहं स सर्वविभजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुक्तो मया नघ एतद् बुद्ध्या बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ॐ तत्नाम पञ्चदशोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः। कृष्णार्पणमस्तु।